नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। यमत्र अश्वती आदौ प्रमुखाः वार्ताः। राहुलाय प्रत्याघातः। बलात् लैंगिकातिक्रमं कृत अभियोगे पूर्व अनुमानात्मकं जमानत प्राप्तिः नास्ति। न्यायबन्धनाय विरोधप्रकरणं नास्तीति न्यायालयः। उच्चन्यायालयं गन्तुं राहुलः। अष्टमदिने अपि गुप्तवासे भवति राहुलः। स्वयं न्यायविचारणायै आत्मसमर्पणाय सङ्केतः। व्लाडिमिर् पुटिनः अद्य भारत-रूस् वार्षिकशिखरसम्मेलने भागं गृह्णीयात्। नरेन्द्रमोदी पुटिन् चर्चा श्वः देहल्यां सम्भविष्यति। व्यापार-रक्षाक्षेत्रे भवेत् मुख्यचर्चा। अद्य सायंकाले भारत-रष्या वार्षिकमेलनाय रष्यायाः प्रेसिडेण्ट् व्लाडिमिर् पुटिन् देहलीम् आगमिष्यति। तस्य सन्दर्शनात् पूर्वमेव भारतीयोत्पन्नानाम् आनयनं 30तमवर्षे अधुना विद्यमानस्य द्विविहितं वर्धनं करिष्यति इति रष्यया प्रख्यापितमासीत्। श्वः प्रातः राष्ट्रपति भवने पुटिन् वर्याय औद्योगिकस्वीकरणं करिष्यति। पश्चात् हैदराबाद हौस् स्थाने लोकराष्ट्रैः वीक्ष्यमाणा मोदी पुटिन् चर्चा भविष्यति। प्रतिरोधव्यापारमेखलासु सहकरणं वर्धयितुं भवति प्रमुखः विषयः। लघुसामान्य मोड्युलार् रियाक्टर् साङ्केतिकविद्यावितरणं, रष्यायाः सैन्ये विद्यमान भारतीयपौराणां सुरक्षितप्रत्यागमनं मिलित्वा विविधाः अंशाः चर्चायां भविष्यति। रष्यायाः S-400 नाम व्योमप्रतिरोधसंविधानम् अधिकं स्वीकर्तुमेव निर्णयः कृतः अस्ति। साമ്പतिकबन्धं शक्तं कर्तुमपि धारणा भविष्यति। रष्या-युक्रेन् युद्धम् आरम्भात् परं प्रथमतया व्लाडिमिर् पुटिन् भारतम् आगच्छति। अद्य सायं प्रधानमन्त्री नरेन्द्रमोदिनः वसतौ पुटिन् वर्याय भोजनसत्कारः निश्चितः अस्ति। वार्तादलं जनम्। हरियाणा बिहार राज्ये NIA परिशोधना सम्प्रवृत्ता अस्ति। राज्यद्वयेऽपि 22 मण्डलेषु भवन्ति परिशोधना। अद्य प्रातः प्रारभ्य एव देशीय अन्वेषण एजेन्सी पक्षात् परिशोधना प्रारब्धा। आतङ्कवादसम्बन्धी प्रचलितं षड्यन्त्रम्, अनधिकृतरीत्या कृतम् आयुधप्रेषणम् इत्यादि विषयेषु आसीत् न्यायविचारणा पञ्जीकरणमिति वरिष्ठनेतारः उदीरितवन्तः। पाकिस्ताने वित्तीयसङ्कटः गम्भीरः समभवत्। औद्योगिकरीत्या व्योमयानसेवासंस्थानां भागांशादयः विक्रयणार्थम् उद्घोषितमस्ति अधिकृताः। डिसेम्बर् मासस्य 23 दिनाङ्के एतत् सम्बन्धि निलामीकरणं भविष्यति इत्यस्ति प्रधानमन्त्री शेहबाज शरीफ इत्यस्य सूचना। 51% व्योमयानसेवासंस्थानां भागांशानां विक्रयणं कर्तुमस्ति निर्णयः। IMF धनसहायप्राप्तेः निर्णायकनिर्देशेषु प्रमुखम् आसीत् औद्योगिकविमानसेवनस्य स्वकार्यवल्करणम्। चतस्रः संस्थाः पाकिस्तान् इण्टर्नेशनल् एर्लैन्स् विभागस्य योग्यतां प्राप्नुवन्। $7 बिलियन् साമ്പतिकसहायम् एव IMF पाकिस्तानाय दत्तम्। $1.8 बिलियन् रूप्यकाणां प्रथम अंशः डिसेम्बर् मासस्य 8 दिनाङ्के पाकिस्तानाय IMF दास्यति। अस्य वर्षस्य अन्तिमसमये PIA स्वीय ओहरि अंशः विपणनं पूर्तीकरणीयम् इत्येव IMF निर्देशः। पाकिस्तान् सैन्यस्य नियन्त्रणे विद्यमान फौजी फर्टिलैजर् संस्थां मिलित्वा बहवः संस्थाः अस्य आवल्यां वर्तते। डिसेम्बर् मासस्य 23 दिनाङ्के विक्रयणं भविष्यति इति पाकिस्तान् प्रधानमन्त्री शहबाज शरीफ अवोचत्। 51% वा अतोपि अधिकं वा ओहरि अंशानां विक्रयणं कर्तुमेव पद्धतिः। അതിരൂക്ഷസാമ്പത്തികപ്രതിസന്ധിः पश्चात् विशेषवाയ്पा पद्धतिः IMF विभागेन पाकिस्तानाय प्रख्यापितमस्ति। അതിരൂക്ഷസാമ്പത്തികപ്രതിസന്ധിः पश्चात् विशेषवाയ്पा पद्धतिः IMF विभागेन पाकिस्तानाय प्रख्यापितमस्ति। एतादृशं साമ്പത്തികപ്രതിസന്ധി पाकिस्तानीयसर्वकारस्य प्रवर्तनेषु बाधां भवितुं साध्यता अस्ति। वार्तादलं जनम्। मधुरे तिरुप्रंकुण्ड्रं स्थानस्य मन्दिरे कृतिका दीपज्वालनं स्थगनं कारयित्वा तमिळ्नाडस्थ प्रशासन संविदा। विरोधाचरणं कृत्वा सन्ति भक्ताः। भजनाजपे प्रतिषेधाचरणे सन्ति सहस्राः।
अभियोगसम्बन्धी न्यायविचारणायै दायित्वं मद्रास् उच्चन्यायालयाय भवति। वैदेशिकराष्ट्रात् अनधिकृतरीत्या पक्षिविभागानां चौर्यं कृत्वा प्रेषणं कृतपर्यटकाः न्यायबन्धने पतिताः। तैलण्डदेशस्थ जनान् नेडुम्बाश्शेरि व्योमयानपत्तने एव कस्टम्स् विभागः न्यायबन्धनं कृतवन्तः। वंशनाशभीषां सम्मुखीकृत 11 पर्यन्तपक्षिणः आसन् एतेषां हस्ते। प्रकरणसम्बन्धी अनुवर्त निदेशग्रहणाय दायित्वं वनविभागाय हस्तान्तरणं कृतमस्ति। सेनाजनेभ्यः नौसेनादिनाशंसां समर्प्य राष्ट्रपति द्रौपदी मुर्मू प्रधानमन्त्री नरेन्द्रमोदी च धैर्यस्य वीरतायाः तथा दृढनिश्चयस्य प्रतीकं भवति भारतीय नौसेना स्वाश्रयितुं स्वीकृत्य एव सेना अधुना नवीनवत्करणस्य मार्गे भवति। राष्ट्रस्य रक्षासंविधा सुदृढं कृतमस्ति। अधुना INS विक्रान्त याने सेनाजनानां साकं दीपावली आचरणं कृतचित्राणि दर्शयित्वा आसीत् प्रधानमन्त्रिणः शुभाशंसा समर्पणम्। देशीयतां पुरस्ताप्य कार्यवाहीं कृत सेनासदस्येभ्यः आशंसा ददाति इति राष्ट्रपति एक्स् सामाजिकपटले अलिखत्। नौसेना भारतस्य समुद्रसीमा प्रान्तानां रक्षाभटः इति उत्तराखण्ड मुख्यमन्त्री पुष्कर सिंह धामी अपि एक्स् मध्ये अलिखत्। वार्तासंस्कृतमत्र सम्बध्यते। अग्रिमवार्तासंस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् TV.com सन्दृश्यतां। शुभं भूयात्।